अथ षष्ठोऽध्यायः। आत्मसंयमयोगः। श्रीभगवानुवाच। अनाश्रितः कर्मफलम् कार्यम् कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। यम् सन्न्यासमिति प्राहुः योगम् तम् विद्धि पाण्डव। न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन। आरुरुक्षोर्मुनेर्योगम् कर्म कारणमुच्यते। योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानम् नात्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः। सुहृन्मित्रार्युदासीन मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततम् आत्मानम् रहसि स्थितः। एकाकीयत चित्तात्मा निराशीरपरिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः। नात्युच्छ्रितम् नातिनीचम् चैलादिनकुशोत्तरम्। तत्रैकाग्रम् मनः कृत्वा यतचित्तेन्द्रियक्रियः। उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये। समम् कायशिरोग्रीवम् धारयन्नचलम् स्थिरः। सम्प्रेक्ष्य नासिकाग्रम् स्वम् दिशश्चानवलोकयन्। प्रशान्तात्मा विगतभीः ब्रह्मचार्यव्रते स्थितः। मनः संयम्य मच्चित्तः युक्त आसीत मत्परः। युञ्जन्नेवम् सदात्मानम् योगी नियतमानसः। शान्तिम् निर्वाण परमाम् मत्संस्थामधिगच्छति। नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः। न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनियतम् चित्तम् आत्मन्येवावतिष्ठते। निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा। यथा दीपो निवातस्थः नेङ्गते सोपमा स्मृता। योगिनो यतचित्तस्य युञ्जतो योगमात्मनः। यत्रोपरमते चित्तम् निरुद्धम् योगसेवया। यत्र चैवात्मनात्मानम् पश्यन्नात्मनि तुष्यति। सुखमात्यन्तिकम् यत्तत् बुद्धिग्राह्यमतीन्द्रियम्। वेत्ति यत्र न चैवायम् स्थितश्चलति तत्त्वतः। यम् लब्ध्वा चापरम् लाभम् मन्यतेनाधिकम् ततः। यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते। तम् विद्याद्दुःखसंयोग वियोगम् योगसंज्ञितम्। स निश्चयेन योक्तव्यः योगो निर्विण्ण चेतसा। सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वानशेषतः। मनसैवेन्द्रियग्रामम् विनियम्य समन्ततः। शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया। आत्मसंस्थम् मनः कृत्वा न किञ्चिदपि चिन्तयेत्। यतो यतो निश्चरति मनश्चञ्चलमस्थिरम्। ततस्ततो नियम्यैतत् आत्मन्येव वशम् नयेत्। प्रशान्तमनसम् ह्येनम् योगिनम् सुखमुत्तमम्। उपैति शान्तरजसम् ब्रह्मभूतमकल्मषम्। युञ्जन्नेवम् सदात्मानम् योगी विगतकल्मषः। सुखेन ब्रह्म संस्पर्शम् अत्यन्तम् सुखमश्नुते। सर्वभूतस्थमात्मानम् सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः। यो माम् पश्यति सर्वत्र सर्वम् च मयि पश्यति। तस्याहम् न प्रणश्यामि स च मे न प्रणश्यति। सर्वभूतस्थितम् यो माम् भजत्येकत्वमास्थितः। सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। आत्मौपम्येन सर्वत्र समम् पश्यति योऽर्जुन। सुखम् वा यदि वा दुःखम् स योगी परमो मतः। अर्जुन उवाच। योऽयम् योगस्त्वया प्रोक्तः साम्येन मधुसूदन। एतस्याहम् न पश्यामि चञ्चलत्वात् स्थितिम् स्थिराम्। चञ्चलम् हि मनः कृष्ण प्रमाथिबलवद्दृढम्। तस्याहम् निग्रहम् मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच। असंशयम् महाबाहो मनो दुर्निग्रहम् चलम्। अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। असंयतात्मना योगः दुष्प्राप इति मे मतिः। वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः। अर्जुन उवाच। अयति श्रद्धयोपेतः योगाच्चलितमानसः। अप्राप्य योगसंसिद्धिम् काम् गतिम् कृष्ण गच्छति। कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति। अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। एतन्मे संशयम् कृष्ण छेत्तुमर्हस्य शेषतः। त्वदन्यः संशयस्यास्य छेत्ता न ह्युपपद्यते। श्रीभगवानुवाच। पार्थ नैवेह नामुत्र। विनाशस्तस्य विद्यते। न हि कल्याणकृत् कश्चित् दुर्गतिम् तात गच्छति। प्राप्य पुण्यकृताम् लोकान् उषित्वा शाश्वती समाः। शुचीनाम् श्रीमताम् गेहे योगभ्रष्टोऽभिजायते। अथवा योगिनामेव कुले भवति धीमताम्। एतद्धि दुर्लभतरम् लोके जन्म यदीदृशम्। तत्र तम् बुद्धिसंयोगम् लभते पौर्वदेहिकम्। यतते च ततो भूयः संसिद्धौ कुरु नन्दन। पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः। जिज्ञासुरपि योगस्य शब्दब्रह्मातिवर्तते। प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः। अनेक जन्म संसिद्धः ततो याति पराम् गतिम्। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः। कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन। योगिनामपि सर्वेषाम् मद्गतेनान्तरात्मना। श्रद्धावान् भजते यो माम् समे युक्ततमो मतः। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः।